ओम नमः सिद्धेभ्यः, ओम नमः सिद्धेभ्यः, श्री वीतरागाय नमः। ओम नमो अर्ते भगवते श्रीमते पार्थ तीर्थंकराय द्वादश गण परिवेष्टाय शुक्ल ध्यानाय पवित्राय सर्वज्ञाय स्वयंभुवे सिद्धाय बुद्धाय परमात्मने परम सुखाय त्रिलोक्यमय व्याप्ताय अनंत संसार चक्र परिमर्दनाय अनंत दर्शनाय अनंत ज्ञानाय अनंत सुखाय अनंत वीरा त्रिलोक्य वशंकराय सत्य ज्ञानाय सत्य ब्राह्मणे धरेन्द्र फंडामंडल मंडिताय ऋष्यादिका श्रावक श्राविका प्रमुख चतुसंगोपसर्ग विनाशनाय घाती कर्म विनाशनाय अघाती कर्म विनाशनाय अपवायम नृत्यों अतिकामं गतिकामं मोधं सर्वोत्सर्गं सर्वविघ्नं सर्वभयं सर्वराज्यभयं सर्वाग्निभयं सर्वशत्रुभयं सर्वचोरभयं सर्वदुष्टभयं सर्वमृगभयं सर्वमच्चक्रं भयं सर्वपरमन्त्रं सर्वशूलरोगं सर्वक्षयरोगं सर्वकुष्ठरोगं सर्वक्रूररोगं सर्वनरमारीं सर्वगजमारीं सर्वाश्मारीं सर्वगौमारीं सर्वमहिषमारीं सर्वधान्यमारीं सर्ववृक्षमारीं सर्वगुलमारीं सर्वपत्रमारीं सर्वपुष्पमारीं सर्वफलमारीं सर्वराष्ट्रमारीं सर्वदेशमारीं सर्वविस्मारीं सर्वेतासाग्निभयानि सर्ववेदनीयं सर्वमोहनीयं सर्वकर्माष्टकम्। ओम सुदर्शन महाराज मम चक्रम विक्रम तेजो बल शौर्य वीर्य शांति कुरु कुरु सर्वजनानंदनम सर्वभव्यानंदनम सर्वगोकुलानंदनम रामनगर खेट करवट मटम पतन द्रोणामुख संभानंदनम सर्वलोकानंदनम सर्वदेशानंदनम सर्वयजानंदनम सर्व दुख हन हन धय धय पच पच कुट कुट शीघ्रम शीघ्रम यत्सुखं त्रिलोकेषु व्याधिवर्षं वर्जितम् अभ्यं क्षयमारोग्यं स्वस्तिरस्तु विधीयते। शिवमस्तु कुलगोत्र धन धान्य सदास्तु। चंद्र प्रभु वासु पूज्य मल्ली वर्धमान पुष्पधन शीतलनाथ मुनिसुरत नैमिनाथ पार्श्वनाथ इत्येभ्यो नमः। श्री शांतिरस्तु शिवमस्तु जयोस्तु नित्यमारोग्यमस्तु सर्वेषां पुष्टिरस्तु तुष्टिरस्तु समृद्धिरस्तु कल्याणमस्तु सुखमस्तु अभिवृद्धिरस्तु कुलगोत्र धन धान्य सदास्तु। श्री शरणं बलायु आरोग्य ऐश्वर्य अभिवृद्धिरस्तु। ओम ह्रीं अणं नमो संपूर्ण कल्याण मंगल रूप मोक्ष पुरुषार्थय भवतु। ओम नमो ते भगवते श्रीमते प्रक्षिणा शेष दोष।